चिदम्बराधीशं चिदं स्वरूपं शरणैकनाथं श्रीनीलगोत्राधिपति वरेण्य सुरेन्द्रवन्यं प्रणतोऽस्मि नित्यं। शङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुभक्षणं सहारवक्षस्थलकौस्तुभास्त्रियं नमामि विष्णु शिरसाश्चतुर्भुजम्। ॐ हरेः ॐ नेमाधोमत्पिन्मानः मा जीवः वस्मै यजमानाय धेहि। ईड्यश्चासीवन्द्यश्च वाज। हरि बोल, हरि हरि बोल, हरि हरि बोल। ओणं प्रणवानस्य वेते दधातु एता ओमस्सुभगा विस्मरो पावि प्रख्योभिस्रायो माना।